सञ्चयः प्रयत्नः च। कस्मिंश्चित् लघुग्रामे अनन्तः नाम कश्चित् आसीत्। सः यदा 18 वर्षीयः अभवत् तदा तस्य पितृवियोगः अभवत्। तावती काले अनन्तस्य विद्याभ्यासः अपि समाप्तः आसीत्। अनन्तः ग्रामे एव स्थिते स्वकीये अल्पे क्षेत्रे कृषिकार्यं कारयन् प्रतिवेशिग्रामस्य भूस्वामिनः जगदीशरायस्य कार्यालये उद्योगं प्राप्तुं प्रयत्नं कुर्वन् आसीत्। वर्षाभ्यन्तरे एव जगदीशरायस्य कार्यालये उद्योगं प्राप्तवान् अनन्तः। जगदीशरायः स्वस्य समीपे कार्यं कुर्वन्तां योगक्षेमं स्वयं विचारयन् तान् सर्वान् अपि स्वपुत्रवत् परिपालयति स्म। उद्योगप्राप्तेः केषाञ्चिद्दिनानाम् अनन्तरम् अनन्तः चिन्तितवान् यत् माता प्रतिवेशिग्रामं प्रति नेतव्या, तत्रैव वासः करणीयः च इति। परन्तु प्रतिवेशग्रामं प्रति गमनम् अनङ्गीकुर्वती तस्य माता उक्तवती, अहं भवतः पिता च अस्मिन् गृहे एव कष्टसुखानि अनुभूतवन्तौ। प्राणनिर्गमनपर्यन्तम् अहम् अत्रैव स्थातुम् इच्छामि। अतः अन्यत्र कुत्रापि न आगमिष्यामि। किन्तु भवान् अन्यत्र वासं करोतु कामम्। यदा भवान् मां द्रष्टुम् इच्छति तदा अत्र आगत्य गच्छतु इति। बहुविधप्रयत्नैः अपि मातुः अङ्गीकारं प्राप्तुम् अशक्तवान् अनन्तः अन्ते तत्र मम भोजनादिव्यवस्थां कः करोति? अहं तु पाककरणं न जानामि इति उक्तवान्। तदा माता मृदुः सन्ती प्रीत्या पुत्रं पश्यन्ती, वधूः सिद्धा एव अस्ति, तां परिणीय तत्र नयतु, समस्या परिहृता भविष्यति इति उक्तवती। अनन्तस्य मातुलस्य शङ्करस्य पुत्री वाणी। तस्याः विवाहः अनन्तेन सह करणीयः इति तयोः बाल्ये एव चिन्तितम् आसीत् अनन्तस्य मात्रा। अनन्तः वाणी च अपि परस्परम् इष्टवन्तौ आस्ताम्। अनन्तः अङ्गीकृतवान् इति कारणेन शुभे मुहूर्ते तयोः विवाहः अभवत्। वाणी पतिगृहं गतवती। केषाञ्चन दिनानाम् अनन्तरं वाणी पत्या सह प्रतिवेशिग्रामे लघुभाटकगृहे वासम् आरब्धवती। अनन्तेन भाटकार्थं स्वीकृते गृहे एकः एव प्रकोष्ठः आसीत्। तयोः कुटुम्बं लघु आसीत् इति कारणात् तद्गृहं वासार्थं तु अनुकूलकरम् आसीत्। ततः वर्षाभ्यन्तरे तयोः एकः पुत्रः जातः। इदानीं गृहे 3 जनाः अभवन्। गृहे वासार्थं स्थलम् अपर्याप्तम् अभवत्। अतः वाणी गृहं बृहत् अन्विष्यतु इति पतिम् उक्तवती। मम आयः अत्यल्पः। एवं स्थिते कथम् अन्यत् गृहम् अन्वेष्टुं शक्नुयाम्? अस्मिन् ग्रामे भाटकम् अधिकम् इति भवती न जानाति वा इति उक्तवान् अनन्तः। किञ्चित् कालं यावत् चिन्तयित्वा वाणी उक्तवती, भवतु, वयम् एव एकस्य नूतनस्य गृहस्य निर्माणं करवाम इति। अनन्तः एतत् श्रुत्वा महता आश्चर्येण, किं वदन्ती अस्ति भवती? भाटकं दातुमेव न शक्नुमः वयम्। एवं स्थिते कथं वा स्वगृहं निर्मातुं शक्नुयाम? दिवा स्वप्नं न पश्यतु इति उक्तवान्। परन्तु वाणी स्वकीयं प्रयत्नं न त्यक्तवती। सा प्राप्ते धने एव यावत् शक्यं तावत् सञ्चयं कृत्वा किञ्चित् सङ्ग्रहणम् आरब्धवती। केषाञ्चित् दिनानाम् अनन्तरं पतिं धनसञ्चयस्य विषयम् उक्तवती सा। एतत् श्रुत्वा अनन्तः हसित्वा, भवत्या सञ्चितात् धनात् 100 पादपरिमिता भूमिः अपि न लभ्यते अस्मिन् ग्रामे। कथम् एकं गृहं निर्मातुं शक्नुमः इति उक्तवान्। तथापि वाणी गृहनिर्माणविषयकम् अनुरोधं न त्यक्तवती। एतस्मिन् समये एव वाणी पुत्रीम् अपि प्रसूतवती। ततः वाण्याः गृहनिर्माणविषयकः अनुरोधः अधिकः जातः। तथापि अनन्तः वाण्याः वचनं निराकृतवान्।
एवमेव दिनानि अतीतानि। कदाचित् अनन्तस्य भूस्वामी स्वस्य समीपे उद्योगं कुर्वद्भ्यः सर्वेभ्यः भूमिं निःशुल्कं वितीर्णवान्। अनन्तेन अपि 1,000 चतुरस्रपादपरिमिता भूमिः प्राप्ता। एतत् सर्वं ज्ञात्वा वाणी, अधुना वा अस्माभिः स्वकीयं गृहं निर्मातव्यमेव। पुत्राः यदा वर्धिताः भविष्यन्ति तदा तेषाम् आवश्यकताः द्रष्टव्याः खलु। तत्काले गृहनिर्माणं सर्वथा अशक्यम्। मम वचनं शृणोतु तावत्। इदानीम् एव गृहनिर्माणस्य कार्यस्य आरम्भः भवतु इति पुनः निवेदितवती। अनन्तः पुनः वाण्याः उत्साहस्य भङ्गः कृतवान्। गृहनिर्माणकार्यं सामान्यम् इति भवती चिन्तयति वा? तदर्थं प्रभूतं काष्ठम् आवश्यकम्, इष्टिकाः, सुधा चापि आवश्यक्यः। कर्मकाराणां वेतनमपि अधिकम् अस्ति। अस्मादृशाः सामान्यजनाः गृहनिर्माणं कर्तुं सर्वथा न शक्नुवन्ति इति। प्रथमम् अस्माकं धनेन भित्तिनिर्माणं कुर्मः, तदनन्तरं छदेः विषये चिन्तयामः इति उक्तवती वाणी। परन्तु अनन्तः तत् श्रुत्वा अपि उत्तरम् अदत्त्वा तथैव कार्यालयं गतवान्। वाणी स्वेन सञ्चितं धनं कियत् अस्ति इति गणितवती। कर्मकरान् आहूय गृहनिर्माणविषये वार्तालापं कृतवती। भूस्वामिना दत्ते क्षेत्रे गृहनिर्माणम् आरब्धवती च। एतन्मध्ये अनन्तः पत्नीं गृहनिर्माणं मास्तु इति वक्तुम् इष्टवान्, परन्तु इतः परं मम वचनं येषा न शृणुयात् इति मत्वा सः तूष्णीं स्थितवान्। अनतिकाले एव भित्तिनिर्माणकार्यमपि समाप्तम्। ग्रामे स्थितम् अग्रजं काष्ठस्य व्यवस्थां करोतु इति सूचितवती वाणी। तस्याः अग्रजः वृषभशकटेन काष्ठानि आनीय दत्त्वा अनुजायाः प्रोत्साहनं कृतवान्। क्रमशः द्वारस्य वातायनस्य च स्थापनकार्यमपि सम्पन्नम्। तावती काले वाण्या सञ्चितं धनं सर्वं व्ययितम् आसीत्। एकदा अनन्तः भोजनं समाप्य यदा विश्रान्तिं स्वीकुर्वन् आसीत् तदा वाणी तम् उद्दिश्य, अस्मभ्यं भवतः मित्रेषु कोऽपि ऋणं न यच्छेयुः वा? छदेः निमित्तं तालवृक्षस्य काष्ठं मृच्छदं च क्रीणीमः चेत् गृहनिर्माणकार्यं समाप्तप्रायम्। एतावत् कृत्वा ताडपत्रैः गृहं यदि आच्छाद्यते तर्हि सुन्दरं न दृश्यते खलु इति उक्तवती। वाण्या उक्तं श्रुत्वा अनन्तः कोपेन तां पश्यन्, अद्यपर्यन्तम् अहं कदापि याचनं न कृतवान्, इतः परम् अपि न करिष्यामि। गृहं नास्ति चेदपि चिन्ता नास्ति, मम गौरवं नष्टं न भवेत् इति उक्तवान्। एतस्याः घटनायाः अनन्तरं दिनद्वयाभ्यन्तरे एव बाल्यसखी वाणीं द्रष्टुम् आगतवती। प्रवृत्तं सर्वं विषयं ज्ञात्वा सा, पूर्वमेव भवती मां किमर्थं न उक्तवती? अस्माकं क्षेत्रे उत्तमाः तालवृक्षाः बहु सन्ति। छदेः निर्माणार्थं यावन्तः वृक्षाः आवश्यकाः तावतः प्रेषयिष्यामि। धैर्येण तिष्ठतु भवती इति उक्तवती। एवं सख्या प्रेषितैः तालकाष्ठैः छदेः निर्माणम् अभवत्। अनन्तरं मृच्छदं क्रेतुं वाणी यन्त्रागारं गतवती। भागशः धनदानेन क्रेतुं शक्यते इति विचार्य ज्ञातवती। परन्तु यन्त्रागारस्य स्वामी तदर्थं कस्यापि प्रतिभूत्वम् आवश्यकम् इति नियमं कृतवान्। कः प्रतिभूत्वं दद्यात् इति चिन्तायां निमग्ना आसीत् वाणी। एवमेव कतिचन दिनानि अतीतानि। एकस्मिन् दिने प्रातः वाणी वातायनस्य समीपे स्थित्वा केशप्रसाधनं कुर्वती आसीत्। तदा वृषभशकटेन मृच्छदान् स्वीकृत्य आगच्छन्तम् अनन्तं दृष्टवती सा। एतद्दृष्ट्वा सा आश्चर्येण बहिः आगतवती। अनन्तः पत्नीं दृष्ट्वा मृदु हसन्, एते सर्वे मृच्छदाः अस्माकं गृहस्य कृते एव।
प्रयत्नः अस्ति चेत् मानवेन साधयितुम् अशक्यं किमपि नास्ति इति भवती निरूपितवती अस्ति। इदानीम् अपि मया किमपि न क्रियते चेत् बहु अन्याय्यं कृतं भविष्यति इति उक्तवान्। पत्यौ जातं परिवर्तनं दृष्ट्वा नितरां सन्तुष्टा वाणी, यदि पूर्वमेव भवान् मम सहकारम् अदास्यत् तर्हि एतावता अस्माकं कष्टं परिहृतम् अभविष्यत् इति उक्तवती। तदा अनन्तः उक्तवान्, किमपि भवतु नाम, भवती लघुगृहवासस्य कष्टं परिहृतवती अस्ति। पत्युः सम्पादनम् अल्पं चेदपि तत्रैव सञ्चयं कृत्वा महत् कार्यमेव साधितवती अस्ति भवती इति। सत्यम्, अस्माकं स्तरानुगुणम् अस्माभिः कृतम् एतद् महत् कार्यमेव इति बहु सन्तोषेण उक्त्वा हसितवती वाणी। कथा समाप्ता।